ॐ अस्य आदित्यहृदयस्तोत्रस्यागस्त्यऋषिः, अनुष्टुप् छन्दः, आदित्यहृदयभूतो भगवान् ब्रह्मा देवता, निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामागस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीं वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व निवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष दैवासुरागणां लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो गणदः कालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः भूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः क्वष्टामार्तण्डकोंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो लभिः अग्निगर्भो विदहपुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमोभेदी ऋङ्ग्यजुः सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीतिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां महिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्वन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये हिनादिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानां चुदेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने त्रितघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः। आयत्येष तपत्येष वर्ष्यत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिधिष्कृतः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवान्। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम सा यदागतम्। एतच्छ्रुत्वा महातेज नष्टशोको भवत् तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य च वेगं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्धं समुपागमत्। सर्वयज्ञेन महता कृतस्तस्य वदे भवान्। अतरविलवदन्निरीक्षयामं मुदितमनाः परमं प्रहृष्यमानः निशिचयपति संशयं विदित्वा सुरगणमाद्य गतो वचा स्वरेति।